श्रीगुरुभ्यो नमः। हरिः ओम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वेस्मारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवादिसम्पुनां सिद्धि वन्दे सारजनार्दनः वेदः शिव शिवो वेदो वेदध्यायि सदा शिव तस्मात् नित्यप्रयुक्तेन वेद एव सदा पठेत्। ॐ हरिः ॐ नो भद्राः कृतावो यन्तो विश्वातो दमधासो अपरीतास उदभिदः देवानो यथा सदामिद विरोधे असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मातृरुजो यतां देवानाक्तोरातिरभिनो निवर्ततां देवानागो सख्यामुपासे देवा वयं देवान आयो प्रतिरन्तो देवसेतान् पोर्भय निबिदा हो महे भयं भगं मित्रमदितिं